नमस्कार मित्राणि शुभसन्ध्या। ये खलु काण्ट्राक्ट् हैस्कूल् टीचर् निमित्तं सिद्धतां कुर्वन्ति तेषां कृते तु सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति। सत्रे अस्माभिः सम्प्रति चर्चयामः, वयं चर्चां कुर्मः सम्प्रति संस्कृतस्य केचन शिक्षणपद्धतीनां सम्पर्के, पुनश्च संस्कृतमनोविज्ञानिकसम्बन्धीय केचन प्रश्नानां सम्पर्के एव। इतः पूर्वं चतस्रः कक्षा सञ्जाताः एव। तेषां कक्षानां लिङ्क् उपरि ऐ बटन् मध्ये उपलभ्यते। तत्र गत्वा भवन्तः तत् सत्रं द्रष्टुम् अर्हन्ति एव। सम्प्रति पुनः केचन परीक्षोपयोगी प्रश्नान् वयम् अत्र चर्चयामः। ये खलु पूर्वम् आन्लैन् मध्ये कक्षा मध्ये भागं ग्रहीतुम् असमर्थाः आसन्, ते इतः एव पठितुम् अर्हन्ति एव। अत्र भवन्तः प्रविशन्तु, निश्चितरूपेण टेलिग्राम् मध्ये प्रविशन्तु, इतः भवन्तः कक्षा सूचनादिकं प्राप्स्यन्ति। सम्प्रति वयं चर्चां कुर्मः प्रश्नानाम् उत्तरसम्पर्के। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। अधोभागे कामेण्ट् कृत्वा एव सूचयन्तु। अन्ते अपि सूचयन्तु भवन्तः कियत् अङ्कान् आनयन्ति इति। प्रथमप्रश्नः अस्ति, अभिनयः कतिविधः भवन्ति? अभिनयः कतिविधः भवति? द्विविधः, चतुर्विधः, त्रिविधः, पञ्चविधः। अभिनयः मुख्यरूपेण सम्बन्धितः भवति भारतस्य नाट्यशास्त्रेण सह। अत्र प्रश्नः आगच्छति, अभिनयः कतिविधः इति? द्विविधः, चतुर्विधः, त्रिविधः, पञ्चविधः। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति, अभिनयः यद् भवति तद् भवति चतुर्विधः भवति। समीचीनं ये जानन्ति वक्तुम् अर्हन्ति एव। अभिनयः मुख्यरूपेण चतुर्विधः भवति। एकं भवति आङ्गिक अभिनयः, पुनश्च भवति सात्विक अभिनयः, वाच्यिक अभिनयः, पुनश्च आहार्य अभिनयः। एवं प्रकारेण अभिनयविषये यदि वयं चर्चां कुर्मः, अभिनयः मुख्यरूपेण चतुर्षु भागेषु विभक्तः भवति। एकं भवति आङ्गिक, एकं स्मरणे स्थापयन्तु, प्रश्नः भवितुं कदाचित् अर्हति परीक्षायां। प्रारम्भिकसमये भवति आङ्गिक, पुनश्च भवति सात्विक, इतोपि द्वयं भवति, एकं भवति वाचिक, एकमस्ति वाचिक, पुनः भवति आहार्य। एवं प्रकारेण अभिनयविधि चतुर्षु भागेषु विभक्ताः भवन्ति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। पूर्वतनसत्रम् अस्माकं किञ्चित् अधिककालः आसीत्। सम्प्रति चर्चा पश्यामः, यथा स्वल्पसमयाभ्यन्तरे कक्षा समाप्ता भविष्यति। दृश्यश्रव्यसाधनेषु प्रमुखं साधनम् अस्ति। अत्र शिक्षण उपकरणानां सम्पर्के प्रश्नः आगच्छति। दृश्यश्रव्यसाधनम् अस्माकं उपकरणे त्रिविधानि भवन्ति। एकं भवति दृश्यः, एकम् अस्ति प्रारम्भिकसमये आगच्छति दृश्यं, पुनश्च अस्ति श्रव्यम्, अन्ते भवति एव दृश्यश्रव्यम् इति। दृश्यं पुनश्च भवति श्रव्यम्, एवं प्रकारेण अन्यम् एकं भवति। इत्युक्ते शिक्षण उपकरणानि त्रिविधं भवति। एकं दृश्यं, श्रव्यं, पुनश्च दृश्यश्रव्यं। दृश्यम् इत्युक्ते यत्र वयं केवलं पश्यामः, यथा चित्राणि, कृष्णफलकम्, अत्र केवलं वयं द्रष्टुं शक्नुमः, तथा किमपि वयं न शृणुमः। किन्तु श्रव्यम् इत्युक्ते यथा आकाशवाणी अस्ति, कीपेड् दूरवाणी इति वक्तुं शक्नुवन्ति, एतस्मात् केवलं शिक्षकस्य मुखात् एव, एतस्मात् वयं केवलं वाणी शृणुमः एव, अतः एते सर्वे श्रव्य उपकरणानि भवन्ति। अनन्तरम् आगच्छति दृश्यश्रव्य उपकरणानि। दृश्यश्रव्य उपकरणेषु प्रोजेक्टर् भवति, दूरदर्शनं भवति, चलचित्रं भवति, इमे सर्वे भवन्ति एव दृश्यश्रव्य उपकरणानि एव। दृश्यश्रव्यसाधनेषु प्रमुखं साधनमस्ति आकाशवाणी श्रव्यसाधनमस्ति, पुस्तकं दृश्यसाधनं, दूरदर्शनम् अत्र समीचीनम् उत्तरं भवति दृश्यश्रव्यसाधनम् इति। श्यामफलकं केवलं दृश्यसाधनमस्ति, अतः समीचीनम् उत्तरमस्ति एव दूरदर्शनम् इति। दूरदर्शनम् अस्माकं दृश्यश्रव्यसाधनं भवति। परवर्ती प्रश्नः अस्ति, तथैव उपकरणसम्पर्के एव अस्ति। दृश्यसाधनानां सर्वोत्तमसाधनं वर्तते। दृश्यसाधनेषु सर्वोत्तमसाधनं किं भवति? श्यामफलकं, पुस्तकं, चलचित्रं, नाटकं। ये अस्माकं दृश्यसाधनानि सन्ति, तेषु दृश्यसाधनेषु उत्तमं सर्वोत्तमं साधनं किमस्ति इति प्रश्नं करोति। पश्यन्तु, उपकरणानां विषये चर्चां करोमि। श्यामफलकं दृश्यसाधनमस्ति, पुस्तकमपि दृश्यसाधनमस्ति, चलचित्रं भवति दृश्यश्रव्य, अतः एतत् न भवितुम् अर्हति। नाटकमपि तद्वदेव दृश्यश्रव्य भवति, अतः प्रथम अथवा द्वितीय एतयोः मध्ये कश्चन नाम एकम् उत्तरं भवति एव। दृश्यसाधनानां सर्वोत्तमसाधनं किं भवति यदि अत्र पश्यामः चेत् समीचीनम् अत्र उत्तरं भवति दृश्यसाधनेषु सर्वोत्तमसाधनं भवति श्यामफलकम् इति। पुस्तकमपि वक्तुम् अर्हन्ति, किन्तु सर्वोत्तमं साधनं किं भवति? दृश्यसाधनेषु उत्तमं साधनं श्यामफलकम्।
यतोहि प्राचीनकालात् चलति प्रचलति श्यामफलकस्य प्रयोगः सर्वत्र भवति, अतः सर्वोत्तमोत्तमं भवति श्यामफलकम् इति। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्थं प्रश्नं पश्यामः। पाठ्यपुस्तकस्य उद्देश्यानि सन्ति। पुस्तकस्य उद्देश्यानि कानि सन्ति? बालकानां ज्ञानस्य सीमायाः विस्तारः, व्यावहारिकज्ञानस्य सम्पादनाय प्रेरणा, प्रेरणा इति अभवत्, क्षम्यतां, प्रेरणा इति स्थाने प्रेरणा इति अभवत्, प्रेरणा इति भवति एव। अस्तु, परवर्ती समये अस्ति छात्राणां कल्पनाशक्तेः विकासः, उपयुक्तानि त्रीणि अपि। पाठ्यपुस्तकस्य उद्देश्यं किम् अस्ति? किमर्थं वयं पाठ्यपुस्तकं व्यवहारं कुर्मः? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति उपयुक्तानि सर्वाणि इति। पाठ्यपुस्तकात् छात्राणां ज्ञानस्य सीमावर्धनं भवति, सत्यमेव, अत्र संशयः नास्ति। व्यावहारिकज्ञानस्य सम्पादनाय प्रेरणा अपि, इत्युक्ते वयं यद् व्यवहारं कुर्मः, व्यावहारिकज्ञानं यदस्ति, यथा यद् वयं व्यवहारं कुर्मः तद् वयं पुस्तकात् न प्राप्नुमः। यत् वयं पठामः तद् जीवने कदाचित् न व्यवहारं भवति, किन्तु व्यवहारे सम्यक् ज्ञानं प्राप्तुं, व्यवहारे स्वच्छता आनेतुं केचन एतादृशाः जनाः भवन्ति ये सम्यक् रूपेण व्यवहारमपि न कुर्वन्ति, ज्ञानिनः भवन्ति किन्तु व्यवहारं सम्यक् न जानन्ति। केचन तादृशाः सन्ति ये व्यवहारं सम्यक् भवति किन्तु ज्ञानं नास्ति। अतः व्यावहारिकज्ञानस्य सम्पादनाय समाजे नाम यदि तिष्ठामः तदर्थम् अस्माभिः किं करणीयः, तदर्थमपि किम् आवश्यकं भवति? पाठ्यपुस्तकस्य आवश्यकता भवति एव। छात्राणां कल्पनाशक्तेः विकासः, छात्राः यथा कल्पनां करिष्यन्ति, स्वप्नं वाक्यं भवति, यदि स्वप्नं न पश्यन्ति चेत् लक्ष्यं कदापि न प्राप्नुवन्ति, अतः स्वप्नम् अवश्यं पश्यन्तु। अतः स्वप्नस्य कल्पनाशक्तेः अपि विकासः करणीयः। अतः विकल्पत्रयाः सन्ति, अतः समीचीनम् उत्तरं भवति उपयुक्तानि त्रीणि अपि। इत्युक्ते पाठ्यपुस्तकस्य उद्देश्यं भवति छात्राणां ज्ञानस्य वर्धनं भवतु, व्यावहारिकज्ञानं प्राप्नुवन्तु, पुनश्च छात्राणां कल्पनाशक्तेः विकासं भवति। एतत् त्रयमेव तत्र मुख्यं लक्ष्यं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतशिक्षणस्य मूल्याङ्कनस्य साधनभूताः भवन्ति। संस्कृतशिक्षणार्थं साधनभूताः इमेषु के सन्ति? बुद्धिपरीक्षा, पुनश्च अस्ति संस्कृतशिक्षणमूल्याङ्कनस्य साधनभूताः भवन्ति। एकं विकल्पः अस्ति अत्र किं? बुद्धिपरीक्षा इति। अन्यमेकं किम् अस्ति? अभिरुचिपरीक्षा, क्षम्यतां, संस्कृतशिक्षणमूल्याङ्कनस्य साधनभूताः इत्युक्ते प्रश्नमेकवारम् अवगच्छन्तु, अनन्तरं विकल्पानां विषये चर्चां कुर्मः। मूल्याङ्कनसम्पर्के प्रश्नः अस्ति एव। संस्कृतं वयं पाठितवन्तः, इदानीं संस्कृतभाषां वयं पाठितवन्तः, तस्य मूल्याङ्कनं कथं कुर्मः इति प्रश्नः अस्ति एव। अधिकं किमपि नास्ति, कन्फ्यूस् एव अत्र करोति, अन्यथा तथा किमपि नास्ति। संस्कृतशिक्षणस्य मूल्याङ्कनं वयं कथं कुर्मः इति बुद्धिपरीक्षाद्वारा, अभिरुचिपरीक्षाद्वारा, आसक्तिपरीक्षाद्वारा, अथ उपयुक्तः सर्वे। पश्यामः चेत् तत्र समीचीनं विकल्पं भवति उपयुक्तः सर्वे इति। उपयुक्तः सर्वे विकल्पः समीचीनः इति। बुद्धिपरीक्षा छात्राः कियत् अधीतवन्तः तद् ज्ञात्वा अपि तस्य मूल्याङ्कनमपि कर्तुं शक्नुमः। छात्राः कियत् पठितवन्तः, कियत् अधीतवन्तः, तदर्थमपि वयं छात्राणां बुद्धिपरीक्षां कर्तुं शक्नुमः। अभिरुचिपरीक्षा तेषां छात्राणां संस्कृते कियत् रुचिः अस्ति तद् ज्ञातुमपि वयं परीक्षां नेतुं शक्नुमः। तेन अपि छात्राणां मूल्याङ्कनं भवितुम् अर्हति। आसक्तिपरीक्षा, तेषाम् आसक्तिः कियत् अस्ति तदर्थमपि तेनापि वयं ज्ञातुं शक्नुमः। अतः सम्यक् विकल्पः अत्र भवति उपयुक्तः सर्वः इति। परवर्ती प्रश्नः अस्ति लघुकाष्ठखण्डस्य व्यवहारः कुत्र क्रियते? लघुकाष्ठखण्डस्य व्यवहारः कस्मिन् स्थाने भवति? तदेव परीक्षणमूल्याङ्कनसम्पर्कीय प्रश्नेषु एव अस्ति प्रश्नः। वस्तुनिष्ठपरीक्षायां, शलाकापरीक्षायां, निबन्धपरीक्षायां, अन्त्य अक्षरी परीक्षणाय। पश्यन्तु, लघुकाष्ठखण्डः अस्ति। लघुकाष्ठखण्डस्य व्यवहारः कुत्र भवति इत्युक्ते परीक्षणसम्पर्कीय प्रश्नः अस्ति एव। परीक्षणं भवति द्विविधम्। एकं भवति प्रारम्भिकसमये भवति लिखितम्, अन्यमेकं भवति मौखिकं। लिखितपरीक्षा अपि द्विविधा भवति। एकं भवति निबन्धात्मक, अन्य एकं भवति वस्तुनिष्ठात्मक। वस्तुनिष्ठामध्ये भ्रमसंशोधनं करोतु, विकल्पं चयनं करोतु, स्तम्भमेलनं करोतु, इमे सर्वे भवन्ति एव। निबन्धमध्ये एकवाक्येन उत्तरं लिखतु, संक्षेपेण उत्तरं लिखतु, दीर्घ उत्तरमूलकं, सरलार्थ, इमे सर्वे आगच्छन्ति दीर्घ उत्तरमूलक एव। एतत्तु लिखितपरीक्षायाः अंशः भवति। इदानीं मौखिकपरीक्षाविषये पश्यन्तु। मौखिकपरीक्षा अपि
भिन्नभिन्नरूपेण मौखिकपरीक्षा केवलं मौखिकं भवति, मौखिकपरीक्षा मध्ये साक्षात्कारः भवति, शलाकापरीक्षा भवति, एवं मौखिकपरीक्षा अपि द्विविधा भवति एव। शलाकापरीक्षायाः व्यवहारः साम्प्रतिकसमये तथा न भवति, केवलं प्राचीनगुरुकुलेषु अथवा यत्र पारम्परिक नाम शिक्षणकेन्द्राणि सन्ति तत्रैव अधिकाधिकं शलाकापरीक्षायाः व्यवहारः भवति। अन्यथा अन्य सर्वत्र एव साक्षात्कारः भवति, इण्टर्व्यू, साक्षात्कारः इत्युक्ते इण्टर्व्यू। इदानीं यत्र कुत्रापि गच्छन्तु तत्र तु साक्षात्कारः निश्चयेन आवश्यकं भवति एव। अतः एतेषु चतुर्षु विकल्पेषु समीचीनविकल्पः किं भवति एकवारं भवन्तः वक्तुम् अर्हन्ति एव। लघुकाष्ठखण्डस्य व्यवहारः कुत्र क्रियते पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति शलाकापरीक्षायाम् इति। इत्युक्ते लघुकाष्ठखण्डस्य व्यवहारः कस्मिन् स्थाने भवति, शलाकापरीक्षायां। यदि कश्चन दत्तवान् शलाकापरीक्षा तस्य जानाति एव कथं भवति। प्रारम्भिकसमये एकं पुस्तकं ये आचार्याः अग्रे भवन्ति ते एकं पुस्तकं स्वीकुर्वन्ति, मध्ये एकं काष्ठखण्डं स्थापयन्ति, अनन्तरं या पृष्ठे आगच्छति तां पृष्ठान् दृष्ट्वा एकं वाक्यं वदन्ति, अनन्तरं ततः यः छात्रः अग्रे उपविशति स तस्य एव गानम् आरम्भं करोति एव। अतः समीचीनविकल्पः अत्र किं भवति, शलाकापरीक्षा इति। ये प्राचीन गुरुकुलेषु अथवा शिक्षणकेन्द्रेषु पठन्ति ते तस्मिन् विषये जानन्ति, आधुनिकमहाविद्यालयछात्राः एतस्मिन् विषये न जानन्ति एव। परवर्ती प्रश्नः अस्ति, उपचारात्मकं शिक्षणं कर्तुं शक्यते। उपचारात्मकं शिक्षणं कर्तुं शक्यते मूल्याङ्कनेन, पाठ्यपुस्तकेन, गुरुमुखेन, न केनापि। उपचारात्मकं शिक्षणं कर्तुं शक्यते। उपचारात्मक इति शब्दस्य अर्थम् एकवारम् अवगच्छन्तु। उपचार इत्युक्ते शब्दस्य अर्थं किं भवति, यदि समस्या अस्ति तस्य उपचारं भवति, ज्वरः भवति चेत् तस्य उपचारं भवति, इत्युक्ते निदानं। या समस्या अस्ति तस्य समाधानम् उपचारं भवति। तथैव उपचारात्मकं शिक्षणं कर्तुं वयं शक्यते केन, नाम मूल्याङ्कनेन। छात्राणां यदा वयं मूल्याङ्कनं कुर्मः तस्मिन् समये अथवा तस्मिन् काले एव वयं तस्य विषयस्य उपचारं कर्तुं शक्नुमः एव। अत्र सम्यक् विकल्पः भवति मूल्याङ्कनेन। मूल्याङ्कनसमये उपचारं भवति। छात्रः अस्माकं यानि 4 कौशलानि सन्ति तत्र तस्मिन् स्थाने कुत्र छात्रस्य समस्या अस्ति, कश्चन छात्रः न पठति चेत् तदर्थं वयं किं कर्तुं शक्नुमः, कश्चन छात्रः न लेखितुं पारयति तस्मिन् समये वयं किं कर्तुं शक्नुमः, एतत् सर्वमेव भवति एव उपचारात्मकशिक्षणे एव आगच्छति एव। उपचारात्मकशिक्षणं कस्मिन् समये कर्तुं वयं शक्नुमः, मूल्याङ्कनेन एव। मूल्याङ्कनस्थाने एव एतत् सर्वमेव आगच्छति एव। परवर्ती प्रश्नः अस्ति, उपचारात्मकशिक्षणं पुनश्च निदानात्मकशिक्षणम् एतयोः सम्बन्धे एकं स्वतन्त्र वीडियो अस्ति, तद् भवन्तः द्रष्टुम् अर्हन्ति एव। अत्यन्तं महत्त्वपूर्णम् अस्ति एव। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति। वस्तुनिष्ठपरीक्षाविषये तु उक्तवान् पूर्वमेव, पुनरेकवारमपि तथापि श्रावयामि। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति। परीक्षां द्विविधं भवति परीक्षणम्। एकं भवति प्रारम्भिकसमये आगच्छति लिखितम्, अन्यमेकं भवति मौखिकम्। लिखितमेव द्विविधं भवति, एकं भवति वस्तुनिष्ठ, अन्यमेकं भवति निबन्धात्मक। वस्तुनिष्ठ भिन्नभिन्नरूपेण भवितुम् अर्हन्ति। बहु विकल्पात्मकप्रश्नाः, बहु समस्यासमाधानप्रश्नाः, रिक्तस्थानं पूरयतु, सत्यासत्यं निर्णयं करोतु, स्तम्भमेलनं करोतु, एवं प्रकारेण भिन्नभिन्नरूपेण प्रश्नाः भवितुम् अर्हन्ति एव। अतः वस्तुनिष्ठपरीक्षाप्रकाराः कीदृशाः भवन्ति, बहु समाधानप्रश्नाः भवन्ति, रिक्तस्थानपूरणम् आगच्छति, सत्यासत्यनिर्णयः आगच्छति। अतः समीचीनविकल्पः अत्र भवति उपयुक्ताः सर्वे इति। उपयुक्ताः सर्वे इति अत्र सम्यक् विकल्पः भवति एव। वस्तुनिष्ठपरीक्षाप्रकाराः कीदृशाः भवन्ति, नाम बहु समाधानयुक्तप्रश्नाः सन्ति, रिक्तस्थानपूरणं प्रश्नाः भवितुम् अर्हन्ति, सत्यासत्यनिर्णय एतादृशाः सर्वे प्रश्नाः अत्र भवितुम् अर्हन्ति एव। तद्वदेव लिखितमध्ये किं भवति, अतिसंक्षेपेण उत्तरं लिखतु, संक्षेपेण उत्तरं लिखतु, अथवा दीर्घ उत्तरमूलकं भवितुम् अर्हति, वाक्यत्रयेण निबन्धलेखनम्, एतत् सर्वमेव निबन्धात्मकप्रश्नेषु आगच्छति एव। परवर्ती प्रश्नं प्रति गच्छामः। नवमः प्रश्नः, यदि भवतः कुत्रचित् समस्या भवति चेत् भवन्तः तस्य तां समस्यामपि अत्र भवन्तः श्रावयितुम् अर्हन्ति, वक्तुम् अर्हन्ति। यदि कक्षायां लिङ्क् न प्राप्नुवन्ति, PDF आदिकं यदि न प्राप्नुवन्ति, तेषां विषये अत्र वयं भवन्तः वक्तुम् अर्हन्ति एव। छात्रस्य ज्ञानात्मकक्षेत्रस्य परीक्षणं कर्तुं शक्यते। छात्रः कियत् पठितवान् तस्य ज्ञानात्मकक्षेत्रस्य परीक्षणं वयं केन कर्तुं शक्नुमः, अध्ययनेन, परीक्षया, पाठ्यपुस्तकेन अथवा भाषणेन। छात्रः कियत् पठितवान्, ज्ञानात्मक इत्युक्ते तस्य मूल्याङ्कनविषये प्रश्नः आगच्छति। छात्रस्य मूल्याङ्कनं वयं केन कर्तुं शक्नुमः, परीक्षणं छात्रः कियत् पठितवान्, छात्रः कियत् अधीतवान्, वयं तत् केन कर्तुं शक्नुमः, केन ज्ञातुं शक्नुमः। तदर्थं वर्षे
किं भवति षण्मासिकपरीक्षा भवति अर्धवार्षिकपरीक्षा भवति सम्यक् विकल्पत्र भवति परीक्षया परीक्षाद्वारा वयं छात्राणां ज्ञानात्मकक्षेत्रस्य परीक्षणं कर्तुं शक्नुमः छात्रः कियत् पठितवान् तस्य ज्ञानं कियत् अस्ति स किं पठितुम् इच्छति कस्मिन् क्षेत्रे तस्य रुचिः अस्ति एतत् सर्वं वयं कथं ज्ञातुं शक्नुमः परीक्षाद्वारा एव अतः समीचीनं विकल्पं भवति परीक्षया इति परवर्ती प्रश्नं प्रति गच्छामः संस्कृतभाषाशिक्षणानां विकासः भवति ये खलु संस्कृतभाषाशिक्षणानां विकासः भवति कौशलैः नाटकैः पठनैः दर्शनैः भाषाशिक्षणाय किं भवति चत्वारि कौशलानि सन्ति एव प्रारम्भिकसमये श्रवणं द्वितीयं भाषणं तृतीयं पठनं चतुर्थं लेखनम् एव एवं प्रकारेण चत्वारि कौशलानि सन्ति एव भाषाशिक्षणानां विकासः केन भवति यदि पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति कौशलैः समीचीनविकल्पः अत्र किं भवति कौशलैः एव संस्कृतभाषाशिक्षणानां विकासः भवति एव चत्वारि नाटकद्वारा किं छात्राणां वयं नाम भाषाशिक्षणस्य कौशलं वर्धयितुं शक्नुमः वा सत्यं किन्तु नाटकमपि एकं कौशलम् अस्ति एव भाषणकौशलस्य एकम् अंशः अस्ति एव पठनमपि एकं कौशलम् अस्ति दर्शनं नाम तेन अपि छात्राणां श्रवणं कदाचित् भवितुम् अर्हति अतः सम्यक् विकल्पत्र किं भवति कौशलैः कौशलद्वारा छात्राणां वयं भाषाशिक्षणस्य विकासं कर्तुं शक्नुमः एव परवर्ती प्रश्नं प्रति गच्छामः प्रश्नः अस्ति बालकेषु कल्पनाशक्तेः विकासः भवति छात्राणां कल्पनाशक्तेः विकासः कदा भवति कक्षानायकविधिना कथाकथनविधिना भाषणविधिना वादविवादविधिना कल्पनाशक्तेः विकासः केन छात्राणां विकासः भवितुम् अर्हति भाषणविधिद्वारा अथवा नाम कथाकथनद्वारा अथवा वादविवाद अथवा किम् अत्र सम्यक् उत्तरं भवितुं किम् अर्हति एकः छात्रः अस्ति स चिन्तयति तस्य चिन्तनशक्तेः विकासः वयं कथं कर्तुं शक्नुमः इति प्रश्नः अत्र आगच्छति एव समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति छात्राणां कल्पनाशक्तेः विकासः कथं कर्तुं शक्नुमः वयं कक्षानायकविधिद्वारा यदि छात्रं वयं मानिटर् कुर्मः चेत् तस्य चिन्तनशक्तेः विकासं भविष्यति वा कथाकथनविधि इत्युक्ते काम्पिटिशन् स्टोरी काम्पिटिशन् तेन भवितुम् अर्हति वा भाषणविधिना भाषणाय वयं तं प्रेरयामः भाषणं ददातु इति तेन भवितुम् अर्हति वा अथवा वादविवादद्वारा समीचीनम् उत्तरं ये जानाति वक्तुम् अर्हति एव अत्र समीचीनम् उत्तरं भवति वादविवादविधिद्वारा इति किमर्थम् इत्युक्ते पश्यन्तु एकं विकल्पम् अहं वदामि वादविवादः इति किमर्थं यः छात्रः भवति सः किं करोति यदा वादविवादः इत्युक्ते भवन्तः चिन्तयामि जानन्ति इति वादविवादद्वारा किं भवितुम् अर्हति नाम तर्कात्मकचिन्तनस्य नाम किं सृष्टिः भवितुम् अर्हति एव कदाचित् सः तर्कं कर्तुम् अर्हति कदाचित् तस्मिन् विषये सः युक्तिं कर्तुम् अर्हति अतः वादविवादविधिः भवितुं न अर्हति भाषणविधिद्वारा तस्य केवलं कथनकौशलस्य विकासं भवति किन्तु कल्पनाशक्तेः विकासं कुत्र भवति कथाकथनविधिः यदि आचरणं करोति स्पर्धा अस्ति कथां वदतु इति इदानीं कथा अस्ति अतः किमपि चिन्तयित्वा वक्तुम् अर्हति यदा अहमपि विद्यालयं गच्छामि छात्रान् कथा वदामि कथया प्रारम्भान्तं किमपि न भवति अथवा सा कथा कुत्रचित् लिखितम् अस्ति अथवा नास्ति तदपि अहं न जानामि मनसि यद् आगच्छेत् तदेव एकं किमपि विचिन्त्य एव छात्राणां कृते वदामि तथैव छात्रा यदि स्वस्य कल्पनाशक्तेः विकासं कर्तुम् इच्छन्ति तदर्थं कथाकथनविधिः अत्र सम्यक् विकल्पः भवति कथाकथनविधेः एव विकासं वयं कर्तुं शक्नुमः एव छात्राणां परवर्ती प्रश्नं प्रति गच्छामः संस्कृतभाषाशिक्षणे अनुवादविधिः का उच्यते अत्र पुनश्च विधिसम्पर्कीय प्रश्नः अस्ति एव पद्धतिसम्पर्कीय प्रश्नः संस्कृतभाषाशिक्षणे अनुवादविधिः इत्युक्ते का उच्यते सूत्रविधिः व्याकरणविधिः भण्डारकरविधिः पारायणविधिः पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति अनुवाद इति अनुवाद इत्युक्ते ट्रान्स्लेशन् पूर्वं ट्रान्स्लेशन् मेथड् न आसीत् 1857 तमे वर्षे एव ट्रान्स्लेशन् मेथड् इत्यस्य प्रारम्भः भवति भारतवर्षे ततः पूर्वं न आसीत् एव पूर्वं तथा न आसीत् एव अतः किं 1856 तमे वर्षे भारते तस्य व्याकरण अनुवादपद्धत्याः आरम्भः भवति अतः तदनुगुणं तस्य आरम्भः करोति कः भण्डारकर डॉक्टर गोपालकृष्ण भण्डारकर महोदय भारते व्याकरण अनुवादपद्धत्याः प्रारम्भं करोति अतः अत्र समीचीनम् उत्तरं भवति भण्डारकरविधिः इति अत्र समीचीनम् उत्तरं किमस्ति भण्डारकरपद्धतिः संस्कृतभाषाशिक्षणे अनुवादविधिः इत्युक्ते का उच्यते भण्डारकरविधिः इति उच्यते परवर्ती प्रश्नं प्रति गच्छामः कुशाग्रसामान्यमन्दबुद्धिछात्राणां कृते कः सिद्धान्तः समुपयुक्तः वैयक्तिकभिन्नताया
कुशाग्र सामान्य मन्दबुद्धिछात्राणां कृते कः सिद्धान्तः समुपयुक्तः इति अत्र प्रश्नः अस्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। पश्यन्तु अत्र प्रश्नः किम् अस्ति एकवारम् अवगच्छन्तु एव। कुशाग्र इत्युक्ते यः अत्यन्तज्ञानी भवति। अहं प्रारम्भिकसमये कुशाग्र इत्युक्ते अहं चिन्तितवान् एव यः दुर्बलछात्रः इति, किन्तु कुशाग्र इति शब्दस्य अत्र अर्थं भवति यः उत्तमछात्रः ज्ञानी छात्रः इति। परवर्तिसमये प्रश्नः अस्ति सामान्य। सामान्य इत्युक्ते मध्यमश्रेणीयछात्रः यथा मदवदीयाः। अनन्तरमस्ति मन्दबुद्धिश्रेणीयछात्राः, ये दुर्बलाः छात्राः भवन्ति, वारं वारं परीक्षासु अनुत्तीर्णाः भवन्ति अथवा अन्यक्षेत्रेषु अनुत्तीर्णाः भवन्ति, तेषां कृते कः सिद्धान्तः समुपयुक्तः। अत्र भाषाशिक्षणसिद्धान्तानां सम्पर्के प्रश्नः अस्ति। कुशाग्र सामान्य मन्दबुद्धिछात्राणां कृते कः सिद्धान्तः समुपयुक्तः। वैयक्तिकभिन्नतायाः सिद्धान्तः, अनुपातक्रमयोः सिद्धान्तः, समवायसिद्धान्तः, मौखिककार्यस्य सिद्धान्तः। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। कुशाग्र सामान्य मन्दबुद्धिछात्राणां कृते कः सिद्धान्तः समुपयुक्तः इत्युक्ते व्यक्तिगतभिन्नतायाः सिद्धान्तः। सर्वे भिन्नभिन्नाः सन्ति, अतः एतेषां कृते नाम किं कः सिद्धान्तः समुपयुक्तः इत्युक्ते व्यक्तिगतभिन्नतायाः सिद्धान्तः एव उपयुक्तः भवति। कुशाग्र सामान्य मन्दबुद्धिछात्राणां कृते व्यक्तिगतभिन्नतायाः सिद्धान्तः एव उपयुक्तः भवति। सर्वेषां कृते भवान् व्यक्तिगतरूपेण यदि ध्यानं ददाति तेन छात्राणां विकासः भवितुम् अर्हति एव। परवर्ति प्रश्नं प्रति गच्छामः। संस्कृतभाषाशिक्षणे प्रथमं मौखिककार्यं ततः लिखितकार्यं च भवेत् इत्यत्र संस्कृतभाषासिद्धान्तः कः। अत्र प्रश्नं करोति, प्रारम्भिकसमये भवान् किं करोति, मौखिककार्यं करोति, परवर्तिसमये किं करोति, लिखितकार्यं करोति। अत्र कः सिद्धान्तः, संस्कृतशिक्षणस्य कः सिद्धान्तः प्रचलति। रुचेः सिद्धान्तः, बहुमुखीसिद्धान्तः, अनुपातक्रमस्य सिद्धान्तः, सक्रियतायाः सिद्धान्तः। पश्यामः चेत् अत्र समीचीनं विकल्पं भवति अनुपातक्रमस्य च सिद्धान्तः। अत्र क्रमस्य पालनं करोति, क्रमस्य इति पदस्य अत्र व्यवहारमस्ति किल, तदर्थं वक्तुं शक्नुमः समीचीनम् उत्तरं। किमर्थं, प्रारम्भिकसमये मौखिककार्यम् इत्युक्ते भाषणं कार्यं चलति, अनन्तरं लिखितकार्यम् आगच्छति अथवा पठनात् परं लिखितम् आगच्छति, अत्र क्रमस्य परिपालनं भवति। अतः समीचीनम् उत्तरं किम् अस्ति एव अनुपात अथवा क्रमस्य च सिद्धान्तः इति। परवर्ति प्रश्नं प्रति गच्छामः। पूर्वज्ञानात् परं नवीनपदेयं प्रदेयम् इत्यत्र शिक्षणसिद्धान्तः किं सूत्रम्। पूर्वज्ञानात् परं नवीनं प्रदेयम् इत्यत्र शिक्षणसिद्धान्तस्य किं सूत्रम् अस्ति। सूक्ष्मात् स्थूलं प्रति, ज्ञातात् अज्ञातं प्रति, संश्लेषणात् विश्लेषणं प्रति, कठिनात् सरलं प्रति। पूर्वज्ञानात् परं पूर्वज्ञानप्राप्ते परं नूतनज्ञानं प्राप्नोति। प्रारम्भिकसमये पूर्वज्ञानं प्राप्नोति, अनन्तरं नूतनज्ञानम् आगच्छति। एतादृशं शिक्षणसूत्रं किम् उच्यते। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति ज्ञातात् अज्ञातं प्रति। ज्ञातं मध्ये किं भवति, पूर्वज्ञानं भवति। पूर्वम् अहं यत् जानामि तदेव भवति पूर्वज्ञानं, ज्ञातः भवति। अनन्तरं भवति नवीनम् इत्युक्ते अज्ञातं भवति। ज्ञातात् अज्ञातं प्रति एव सम्यक् विकल्पः अत्र भवति एव। ज्ञातात् अज्ञातं प्रति, पूर्वज्ञानात् परं नवीनज्ञानं प्रदेयम्। परवर्ति प्रश्नं प्रति गच्छामः। गुरुमुखम् इत्यत्र साधनं भवति। शिक्षकस्य मुखं वा गुरुमुखं कीदृशं साधनं भवति। अत्र नाम उपकरणसम्पर्के अस्ति इति वक्तुं शक्नुमः एव। भाषाकौशलं, श्रवणकौशलं, लेखनकौशलं, पठनकौशलं। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति गुरुमुखं श्रवणकौशलस्य एकं साधनम् अस्ति। गुरुमुखात् वयं किं शृणुमः, वयं श्रुत्वा अस्माकं स्मरणे स्थापयामः एव। तत् केवलम् एकं किं वदामः, एकं श्रव्य उपकरणमस्ति इति वक्तुं शक्नुमः। यतोहि गुरुमुखे न लिखितं किमपि भवति। अतः गुरुमुखं कीदृशं साधनमस्ति इत्युक्ते श्रवणकौशलात्मकं साधनमेकं भवति। परवर्ति प्रश्नं प्रति गच्छामः। संस्कृत अध्यापनस्य श्रव्यदृश्यसाधनं वर्तते। संस्कृत अध्यापनक्षेत्रे श्रव्यदृश्यसाधनम् एतेषु किं भवति। सामान्यरूपेण पश्यामः चेत् श्रव्यदृश्यसाधनं किम् इति प्रश्नं करोति, अधिकं किमपि नास्ति एव। प्रश्नः अस्ति संस्कृत अध्यापनस्य श्रव्यदृश्यसाधनं किम् अस्ति। उपकरणानि विधानि भवन्ति, एकं दृश्यं, द्वितीयं श्रव्यं, तृतीयं भवति दृश्यश्रव्यम्। अत्र प्रश्नं करोति दृश्यश्रव्य उपकरणं किम् अस्ति। सम्यक् विकल्पः भवति दूरदर्शनम् इति। यतोहि प्रतिकृति इत्युक्ते मॉडेल् भवति केवलं दृश्यं, श्यामपट्टः भवति दृश्यं, ध्वन्याभिलेखः एतदपि तद्वदेव दृश्यमेव भवति। अभिलेखानि अतः सम्यक् विकल्पः दूरदर्शनं किं भवति,
अतः इतः वयं द्रष्टुं शक्नुमः, इतः वयं श्रोतुमपि शक्नुमः। अतः सम्यक् विकल्पः दूरदर्शनम् इति भवत्येव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति संस्कृतभाषाशिक्षणे नगरस्य भौगोलिकीस्थितिम् अवगन्तुं कस्य अधिगमसाधनस्य प्रयोगं कर्तुं शक्नुमः। इदानीं चिन्तयन्तु, भवन्तः संस्कृतं पाठयन्ति, तत्र भौगोलिकस्थितिविषये अत्र विषयम् आगच्छति। तस्मिन् स्थाने कस्य अधिगमसाधनस्य प्रयोगं कर्तुं शक्नुमः एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। संस्कृतभाषाशिक्षणसमये नगरस्य भौगोलिकीस्थितिः अवगन्तुं कस्य अधिगमसाधनस्य प्रयोगं कर्तुं शक्यते एव। मानचित्रं, प्रारम्भिकसमये अस्ति मानचित्रं, रेखाचित्रं, पत्राकस्य, श्यामपट्टस्य। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति पश्यन्तु। यदि किमस्ति एकं भौगोलिकस्थितिविषये पाठयितुं भवन्तः इच्छन्ति, तदर्थं किम् आवश्यकं भवति? मानचित्रमेव। यदि भवन्तः शिक्षणसमये यदि देहली इति विषयः भवतः पाठनसमये अस्ति, अथवा पाटलिपुत्र इति बिन्दुः भवति, एतादृश यदि बिन्दुः आगच्छति, तस्मिन् स्थाने तस्य पाटलिपुत्र इति विषयः अस्ति भवतः शिक्षादानसमये, तस्मिन् समये भवन्तः किं कुर्वन्ति? उपकरणरूपेण मानचित्रस्य प्रयोगं कुर्वन्ति पाठनायतिसारं प्रदर्शयितुं। तत्र मानचित्रस्य एव प्रयोगं कुर्वन्ति। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकस्य स्थानं शिक्षणे महत्त्वपूर्णं विद्यते। पाठ्यपुस्तकस्य स्थानं शिक्षणे कीदृशं भवति? महत्त्वपूर्णं किमर्थं विद्यते? बालकानां ज्ञानस्य सीमायाः विस्ताराय, व्यावहारिकज्ञानस्य सम्पादनाय, छात्रेषु स्वाध्याय प्रति रुच्युत्पादनाय, अथवा उपयुक्तानां सर्वेषाम् उद्देश्यानां सम्पादनाय। पाठ्यपुस्तकस्य स्थानं शिक्षणे महत्त्वपूर्णं किमर्थम् इति प्रश्नं करोति एव। पाठ्यपुस्तके शिक्षाक्षेत्रे पाठ्यपुस्तकस्य स्थानं महत्त्वपूर्णं किमर्थमस्ति इति तत्र प्रश्नं करोति। पश्यामः चेत् तत्र समीचीनं विकल्पं भवति उपयुक्तानां सर्वेषाम् उद्देशानां सम्पादनाय। पाठ्यपुस्तकेन छात्राणां ज्ञानस्य सीमा विस्तारं भवति। पाठ्यपुस्तकं भवति, छात्र स्वल्पं जानाति, इदानीं सः एकं पुस्तकं पठति, अतः विज्ञजनाः अपि पुस्तकम् अधिकाधिकं पठन्ति। अहं प्रायः पश्यामि, ये खलु विज्ञजनाः सन्ति ते अधिकाधिकं पठन्ति एव, यतोहि पठने एव हानिः न भवति। अतः पाठ्यपुस्तकं किं कुर्वन्ति? बालकानां ज्ञानस्य सीमा विस्तारं करोति, वर्धयति एव। व्यावहारिकज्ञानमपि छात्राणां वर्धनं भवति। कथं व्यवहारं करणीयं, कथं समाजे स्थातव्यम् इत्यादि ज्ञानमपि प्राप्नुवन्ति। पुनश्च पाठ्यपुस्तकं छात्राणां स्वाध्यायं प्रति अपि रुचि उत्पादनं करोति। अतः समीचीनविकल्पः अत्र भवति उपयुक्तानां सर्वेषाम् उद्देशानां सम्पादनार्थम् इति। परवर्ती प्रश्नम् अस्ति शिक्षणविधीनां समीकरणे शिक्षास्तरस्य उन्नतीकरणे च सहायकं भवति। शिक्षणविधीनां समीकरणे इत्युक्ते अस्माकं विधयः सन्ति, व्याकरण अनुवादविधि, प्रत्यक्षविधि, परोक्षविधि, एतेषां विधीनां समीकरणं कुर्मः वयं। पुनश्च शिक्षास्तरस्य उन्नतिं कुर्मः। अस्माकं शिक्षास्तरः कथमस्ति, वयं कथं पठामः, एतदर्थं एतदर्थं सहायकं किं भवति? पाठ्यपुस्तकं, मूल्याङ्कनं, गृहकार्यम्, अध्यापनं। समीचीनं विकल्पम् अत्र किं भवितुम् अर्हति? भवन्तः वक्तुम् अर्हन्ति एव। शिक्षणविधीनां समीकरणे शिक्षास्तरस्य च उन्नतीकरणे च सहायकं भवति। कः सहायकं भवति इति प्रश्नं करोति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षणविधीनां समीकरणे शिक्षास्तरस्य उन्नतिनिमित्तं किं सहायकं भवितुम् अर्हति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति मूल्याङ्कनम् इति। मूल्याङ्कनं वयं यदि प्रत्येकस्मिन् स्तरे कुर्मः, वयं प्रत्यक्षपद्धतिद्वारा छात्रान् पाठयामः, तेन छात्राणां लाभः भवति वा अथवा न भवति तस्य मूल्याङ्कनं कुर्मः। पुनश्च अस्माकं शिक्षणस्तरः कथमस्ति, अहं यत् पाठयामि तद् भवताम् अवगमनं भवति अथवा न भवति, एतत् सर्वं ज्ञानार्थम् अहं किं करोमि? मध्ये मध्ये एतस्य फीड्बेक् अपि नयामि। एतत् किमस्ति? मूल्याङ्कनम् अस्ति एव। अतः अत्र किं वदति? शिक्षणविधीनां समीकरणे शिक्षास्तरस्य च उन्नतीकरणे च सहायकं किं भवति? मूल्याङ्कनम् इति। समीचीनविकल्पः मूल्याङ्कनम् इति। मूल्याङ्कनद्वारा एव वयम् अस्माकं शिक्षणस्य एव स्तरम् उन्नतीकरण इत्यादीनाम् अपि समाधानं कर्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति छात्राणां गृहकार्यस्य मूल्याङ्कनं भवितुं शक्नोति। बाह्यमूल्याङ्कनं, साक्षात्कारेण, आन्तरिकमूल्याङ्कनं, सम्भाषण। मूल्याङ्कनसम्पर्के पुनश्च एकं प्रश्नमस्ति। छात्राः गृहकार्यं कृतवन्तः अथवा न कृतवन्तः, किमर्थं न कृतवन्तः, एतत् सर्वं वयं केन मूल्याङ्कनं कर्तुं शक्नुमः, अथवा छात्राणां गृहकार्यस्य मूल्याङ्कनं भवितुं शक्नोति, केन भवितुम् अशक्नोति।
बाह्यमूल्याङ्कनम् अथवा आन्तरिकमूल्याङ्कनम् अथवा साक्षात्कार सम्भाषण मूल्याङ्कनं भवति द्विविधम्, एकम् अस्ति आन्तरिकम्, अन्यमेकं भवति बाह्यमूल्याङ्कनम्। अत्र छात्राणां गृहकार्यस्य मूल्याङ्कनं केन भवितुं शक्नोति इत्युक्ते आन्तरिकमूल्याङ्कनद्वारा। छात्राणां गृहकार्यस्य मूल्याङ्कनम् आन्तरिकमूल्याङ्कनद्वारा भवितुम् अर्हति एव। परवर्ती प्रश्नः अस्ति, शलाका परीक्षा भवति। शलाका परीक्षा एका कीदृशी परीक्षा भवति? मौखिक अन्तर्गत, लिखित अन्तर्गत, उभय अन्तर्गत, प्रश्न अन्तर्गत। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। शलाका परीक्षा कीदृशी एका परीक्षा अस्ति इत्युक्ते शलाका परीक्षा एकं भवति मौखिकी परीक्षा। यदि पश्यामः सम्यक् उत्तरम् अत्र किं मौखिकी परीक्षा भवति। शलाका परीक्षा विषये बहुवारम् उक्तवान्, अतः पुनश्च अहं न वदामि। शलाका परीक्षा कीदृशी एका परीक्षा इत्युक्ते शलाका परीक्षा एका मौखिकी परीक्षा भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। छात्राणां दैनिककार्याणां सर्वासां परीक्षाणां च मूल्याङ्कनं कर्तुं मूल्याङ्कनं भवेत्। आन्तरिकमूल्याङ्कनं, बाह्यमूल्याङ्कनं, सततमूल्याङ्कनं परीक्षया। छात्राणां दैनन्दिनकार्यस्य मूल्याङ्कनं वयं केन कर्तुं शक्नुमः इति प्रश्नः अत्र भवत् अस्ति एव। छात्राणां छात्राः प्रतिदिनं यत् किमपि कार्यं कुर्वन्ति तस्य परीक्षणं वयं मूल्याङ्कनम् अस्माकं केन भवितुम् अर्हति। पश्यामः चेत् अत्र समीचीनं विकल्पः भवति सततमूल्याङ्कनं। छात्राणां दैनन्दिनजीवने किं कुर्वन्ति तत् सर्वं सततमूल्याङ्कनद्वारा कर्तुं वयं शक्नुमः एव। परवर्ती प्रश्नः अस्ति, भाषाकौशलानाम् अध्यापनं भवेत्। यत् अस्माकं भाषाकौशलानि सन्ति तेषाम् अध्यापनं कथं भवेत्? अनुकरणमाध्यमेन, पृथक्तया, विस्तृतरूपेण, सामग्रिकरूपेण। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। भाषाकौशलानाम् अध्यापनं कीदृशं भवेत् अथवा कथं भवेत्? पश्यामः चेत् अत्र समीचीनं विकल्पं भवति सामग्रिकरूपेण, सम्यक् रूपेण एव भवेत् एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रारम्भिकबालान् शिक्षिका चित्राङ्कनं रङ्गकार्यं कर्तुं प्रोत्साहयति, एवं सा च किं कर्तुम् इच्छति? ये खलु प्रारम्भिकलघुबालाः सन्ति तेषां कृते शिक्षिका किं करोति? चित्राङ्कनं, रङ्गकार्यम् इत्यादि कर्तुं नाम वदति, प्रोत्साहं ददाति एव। अनेन तस्य कः लाभः भवति इति प्रश्नः अत्र अस्ति। कक्षायाः निरवतां स्थापयितुं विद्यार्थिनः कार्यव्यस्ततां करोति। कक्षामध्ये छात्राः यथा निरवतां भविष्यन्ति तदर्थं सः किमपि छात्रान् कर्तुम् आदिशति एव। सूक्ष्म मोटर् कौशलस्य विकासं करोति। छात्राणां सविधे यत् लघुचिन्तनस्य कौशलमस्ति तस्य विकासं कर्तुम् इच्छति। अथवा उद्यमानानां बालकलाकाराणां कृते अवसरं ददाति। ये खलु उद्यमानाः बालाः सन्ति तेषां कलायाः विकासः भवतु तदर्थं सः अवसरं ददाति। सामान्यतया छात्रान् कार्यव्यस्ततां करोति। अत्र पश्यामः चेत् प्रथमः विकल्पः, अन्तिमः विकल्पः अशुद्धं भवति। किं सम्यक् भवति इत्युक्ते उद्यमानानां बालकलाकाराणां कृते अवसरं एतदपि एकं सम्यक् विकल्पः भवितुम् अर्हति। उद्यमानानां बालकलाकाराणां कृते एव अवसरं ददाति। सूक्ष्ममोटोर्कौशलस्य विकासं कुत्र भवति? यदि सः किमपि कार्यं ददाति, एकं लघुगृहस्य निर्माणं कर्तुं वदति मूर्तिकया, एतत् सर्वम् आगच्छति सूक्ष्ममोटोर्कौशले। परवर्ती प्रश्नः अस्ति, मौखिकभाषाकौशलस्य विकासार्थं निम्नलिखितेषु कः प्रयोगः सर्वाधिक उपयोगी भविष्यति? मौखिकभाषाकौशलस्य विकासार्थं छात्राणां भाषणकौशलस्य विकासम् अथवा पठनकौशलस्य भाषणकौशलस्य इति भाषाकौशलस्य विकासार्थं निम्नलिखितेषु कः प्रयोगः? छात्राः यथा सम्यक् रूपेण मुखं भाषणं विद्याप्रमाणं। यदि भाषणम् अस्माकं मुखे भवति, यदि कश्चन उत्तमरूपेण वदति, उत्तमवक्ता एव सर्वज्ञानी इति सर्वे चिन्तयन्ति। अतः मौखिकभाषाकौशलस्य विकासार्थं निम्नलिखितेषु कः प्रयोगः सर्वाधिक उपयोगी? कवितानां पठनम् एकलं सामूहिकं च। छात्राणां कृते वदामः, भवन्तः एकं कवितां पठन्तु, एकाकी पठतु अथवा सामूहिकरूपेण पठतु, अनेन भवितुम् अर्हति भाषाकौशलस्य विकासं न। परवर्ती विकल्पः अस्ति नाट्य अभिनयेन सहभागः। यदि नाटक इत्यादि कर्तुं वयं वदामः तेन भवितुम् अर्हति, अतः एतत् कदाचित् भवितुम् अर्हति। सम्यक् विकल्पः। शिक्षकस्य पठनात् परं पाठ्यपुस्तकस्य एकस्य पाठस्य सामूहिकरूपेण पठनम्, अनेन किं भवति? ये कुशाग्रछात्राः सन्ति, ये उत्तमाः छात्राः सन्ति तेषां विकासः भवितुम् अर्हति, अतः अयं विकल्पः शुद्धं भवति। शिक्षकम् अनु सामूहिकरूपेण शब्दानां शुद्ध उच्चारणम् अभ्यासः। शिक्षकः यथा वदति अथवा यथा पाठयति तस्य तदनन्तरं सामूहिकरूपेण शब्दानां शुद्ध उच्चारणार्थं वयं वदामः, तेन भवितुम् अर्हति वा? न। अत्र सम्यक् विकल्पः किं भवति? नाट्य अभिनयमाध्यमेन। यदि नाटकं करोति सः तत्र नाटकमध्ये भागं गृह्णाति, तेन तस्य एव मौखिकभाषाकौशलस्य अथवा भाषणकौशलस्य विकासं भवितुम् अर्हति। परवर्ती प्रश्नः अस्ति, यथा पाठे निर्दिष्टं तथा कथया घटनानां क्रमः योजयितुं तृतीयकक्षायाः शिक्षिका छात्रा निर्दिशति।
एषः कार्यकलापः साहाय्यं करिष्यति। पाठन अवबोधे, बोधनीय प्रविष्टि, बालानां लेखनकौशलस्य विकासे, बालानां वार्तालापसमयस्य सीमावर्धनम्। यथा पाठे कथयः घटना इत्यादि योजयितुं यथा पाठे लिखितमस्ति तथैव एकं नूतनं विषयम् अथवा एकं यथा पाठे एकं कथा लिखिता अस्ति, यथा रामायणम् अस्ति, रामायणस्य एकं भागं शिक्षकः श्रावयति अथवा संक्षेपेण रामायणं श्रावयति, अनन्तरं वदति एतादृशम् एकं कथां वदतु इति, अथवा समानरूपेण तामेव कथां श्रावयतु इति। एतत् कुत्र आगच्छति इति, एषः कार्यकलापः साहाय्यं करिष्यति। पठन अवबोधे अथवा बोधनीय प्रविष्टि, बालानां लेखनकौशलस्य विकासे अथवा बालानां वार्तालापसमयस्य सीमावर्धनं। चतुर्थविकल्पः तु कदापि न भवितुमर्हति, यतोहि चतुर्थविकल्पे नकारात्मकम् अस्ति एव। वार्तालापः छात्राः अधिकं कुर्वन् तदर्थं न। पूर्वं पश्यन्तु, बालानां लेखनकौशलस्य विकासे छात्राः एतद् कर्तुं ददाति, न तु लेखितुं ददाति, अतः अयं विकल्पः अपि न भवति। बोधनीय प्रविष्टि, तेषां ज्ञानग्रहणं कियत् अभवत् तद् ज्ञातुं भवति, नाम तदर्थं सा दत्तवती वा, सम्यक् भवितुमर्हति कदाचित् विकल्पयं। पठन अवबोधे, छात्राः किं पठितवन्तः तद् ज्ञातुं न, अत्र समीचीनविकल्पः किं भवति, द्वितीयविकल्पः एव। छात्राः तामेव कथां कियत्पर्यन्तम् अधीतवन्तः अथवा कियत् तेषां स्मरणे अस्ति तदेव ज्ञातुमेव एतादृशी व्यवस्थामेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। 28 प्रश्नः अस्ति। द्वितीयकक्षायाः शिक्षिका कक्षास्थितवस्तूनि लिखितशब्दानां नामानि कृतवती। एतेन छात्राणां प्रकृतवस्तुभिः सम्बन्धस्थापने सहायता भविष्यति। एवं विधं कार्यं छात्राणां सम्बन्धनं करिष्यति। व्याकरणज्ञानस्य, लेखनकौशलस्य, शब्दज्ञानस्य, हस्ताक्षरस्य। एकं का अस्ति, शिक्षिका अस्ति, स कक्ष्यां यानि वस्तूनि सन्ति तेषां वस्तूनां नामानि सः लिखति एव, लिखित्वा स्थापयति। पुनश्च प्रकृतवस्तुभिः सम्बन्धं स्थापयति। यथा एकं गजस्य एकं चित्रम् आनयति, तस्य अधः लिखति एव गजः इति। अश्वस्य चित्रं दर्शयति, तत्र अधः लिखति एव अश्वः इति। अनेन छात्राणां कस्य कौशलस्य विकासं भवति अथवा कुत्र छात्राणां कस्य ज्ञानस्य विकासः भविष्यति। पश्यामः चेत् समीचीनविकल्पः भवति शब्दज्ञानस्य इति। कस्य ज्ञानस्य विकासं भविष्यति, शब्दज्ञानस्य विकासः भविष्यति एव। परवर्ती प्रश्नं प्रति गच्छामः। अधोलिखितेषु किं बालानां भाषादक्षतायाः आकलने न्यूनं प्रभावकारी भवेत्। अध ये विकल्पाः सन्ति तेषु विकल्पेषु बालानां भाषादक्षतायाः विकासे अत्यन्तं न्यूनं प्रभावकारी भवेत्, अधिकं प्रभावकारी भवेत्। कथाकथनं, कथालेखनं, वृत्तवर्णनं, श्रुतलेखनं भाषादक्षतायाः आकलने न्यूनं प्रभावकारी, अधिकं प्रभावकारी भवेत्। अधोलिखित किं भाषादक्षतायाः विकासे पश्यन्तु, कथाकथनं कुर्मः चेत् छात्राणां कल्पनाशक्तिः विकासः भवति, अतः अयं विकल्पः कदापि अत्र भवितुं न अर्हति एव। कथालेखने अत्रापि छात्रः किं करोति, कथां लिखति, कल्पनाशक्तिः विकासः भवति। वृत्तलेखनम्, इदानीं कार्यक्रमः तस्य वृत्तं लिखति, अनेन अपि किं भवति, छात्रस्य कल्पनाशक्तिः तो भाषादक्षता विकासः भविष्यति एव। किन्तु श्रुतलेखने किम् अस्ति, शिक्षकः यत् वदति अथवा यत् शृणोति सः तदेव लिखति, अत्र तस्य भाषादक्षतायाः विकासं न भवति। यत् शृणोति तदेव करोति, यत् इन्पुट् भवति तदेव औट्पुट् भवति। अनेन एव छात्राणां भाषादक्षतायाः आकलनं कर्तुं न शक्नुमः वयं। छात्रः तस्य भाषाशुद्धता कियत् अस्ति, तस्य कल्पनाशक्तिः कियत् अस्ति, तदर्थं वयं किं कर्तुं शक्नुमः, कथाकथनं प्रक्रियां चालयितुं शक्नुमः, कथालेखनप्रक्रियां चालयितुं शक्नुमः, वृत्तवर्णनम् एतादृशव्यवस्था अपि कर्तुं शक्नुमः एव। अतः अत्र सम्यक् विकल्पः भवति, केन छात्राणाम् एव भाषादक्षतायाः न्यूनं प्रभावकारी भवति, तद्भवति एव श्रुतलेखनम् इति। परवर्ती अथवा अन्तिमं प्रश्नं प्रति गच्छामः। अन्तिमं प्रश्नः अस्ति। अधलिखितेषु निर्देशेषु छात्राणां भाषाक्षमता विकासार्थं किं सर्वाधिकम् उपयोगी भवेत्। भवतः प्रियपुस्तकेषु एकतमस्य नाम वदतु। रोचते इति पदस्य प्रयुज्यम् एकं वाक्यं निर्मातु। भवतः पुनश्च भवतः मातुश्च मध्ये एकं संवादः लिखतु, अथवा स्वपठितकवितायाः कवेः नाम लिखतु। अत्र प्रश्नं करोति, एकः छात्रः अस्ति, छात्राणां भाषाक्षमता विकासार्थं सर्वाधिकम् उपयोगी किं भवेत्। अत्र पश्यामः चेत् छात्रः कियत् ज्ञानम् अस्ति तस्य छात्रस्य ज्ञातुं वयं किं कर्तुं शक्नुमः, छात्रस्य भाषाशुद्धता कियत् अस्ति, तस्य भाषाज्ञानं कियत् अस्ति, तत् ज्ञातुं वयं किं कर्तुं शक्नुमः। अत्र पश्यामः चेत् 4 विकल्पाः सन्ति। तेषु विकल्पेषु अत्र समीचीनं भवति छात्रः किं पठितवान्, किं कृतवान्, एतत् ज्ञातुं वयं तस्य भाषाकौशलं ज्ञातुं वयम् एतत् कर्तुं शक्नुमः।
भवतः पुनश्च भवतः मातुश्च मध्ये एकं संवादं लिखतु। अत्र छात्रः किं करोति, कल्पनाशक्तिविकासः भवति एव। सः चिन्तयति माता किं वदति, तस्य मातुः विषये अपि किमपि पञ्चवाक्यानि लिखति, पुनश्च तस्य भाषा शुद्धता अपि आगच्छति। वयम् इतः ज्ञातुमपि शक्नुमः यद् तस्य शुद्धता कियत् अस्ति, तस्य भाषाज्ञानं कियत् अस्ति, तस्य शब्दज्ञानं कियत् अस्ति, तत् सर्वं वयं ज्ञातुं शक्नुमः। अतः समीचीनम् अत्र विकल्पः भवति, भवतः पुनश्च भवतः मातुश्च मध्ये एकं संवादं लिखतु इति। परवर्ती तु प्रश्नः नास्ति एव मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं केचन परीक्षोपयोगी प्रश्नानां सम्पर्के आलोचितवन्तः। प्रत्यहम् एतादृश नाम प्राक्टिस् सेट् आगच्छति एव, भवन्तः अपि भागं ग्रहीतुम् अर्हन्ति। स्वस्य मूल्याङ्कनमपि स्वयं कुर्वन्तु। या कापि समस्या भवति तदपि भवन्तः कामेण्ट् बाक्स् मध्ये निश्चयेन सूचयन्तु, तस्य समाधानं यथा कथञ्चित् वयं कर्तुं शक्नुमः एव। विरमामि मित्राणि, पुनः अग्रिमसत्रे मिलामः। तावत्पर्यन्तं जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रि।